दशमस्कन्धः अथ 63तमोऽध्यायः 63rd chapter. श्रीशुक उवाच अपश्यतां च निरुद्धं तद्बन्धूनां च भारत चत्वारो वार्षिका मास व्यतीयुः अनुशोचता नारदा तदुपाकर्ण्य वार्ताबद्धस्य कर्म च प्रययुषोणितपुरं वृष्णयः कृष्णदेवताः प्रद्युम्नो युयुधानश्च गदः साम्बोऽथ सारणः नन्दोपनन्दभद्राद्या रामकृष्णानुवर्तिनः अक्षौहिणीभिः द्वादशभिः समेता सर्वतो दिशम् रुरुदुः बाणनगरं समन्तात् सात्वतर्षभाः भज्यमानपुरोध्यान प्राकाराट्टालगोपुरं प्रेक्षमाणोरुषाविष्टः तुल्यसैन्योऽभिनिर्ययौ बाणार्थे भगवान् रुद्रः ससुतैः प्रमतैर्वृतः आरुह्य नन्दिवृषभं युयुधे रामकृष्णयोः आसीत् सुतुमुलं युद्धम् अद्भुतं रोमहर्षणं कृष्णशङ्करयो राजन् प्रद्युम्न गुहयोरपि कुम्भाण्डकूपकर्णाभ्यां बलेन सह संयुगः साम्बस्य बाणपुत्रेण बाणेन सह सात्यकेः ब्रह्मादयः सुराधीशा मुनयः सिद्धचारणाः गन्धर्वाप्सरसो यक्षा विमाने द्रष्टुमागमन् शङ्करानुचराचौरिः भूतप्रमथगुह्यकान् डाकिनीर्यातुधानाश्च वेतालान् सविनायकान् प्रेतमातृपिशाचांश्च कूष्माण्डान् ब्रह्मराक्षसान् द्रावयामास तीक्ष्णाग्रैः शरेशार्गदनुश्युतैः पृथक्विधानि प्रायुङ्क्त पिनाकीयस्त्राणि शार्ङ्गिने प्रत्यस्त्रैः शमयामास शार्ङ्गपाणिः अविस्मितः ब्रह्मास्त्रस्य च ब्रह्मास्त्रं वायव्यस्य च पार्वतम् आग्नेयस्य च पार्जन्यं नैजं पाशुपतस्य च मोहयित्वा तु गिरिशं जृम्भनास्त्रेण जृम्भितं बाणस्य पृतनां शौरिः जघानासिगदेषुभिः स्कन्दः प्रद्युम्नबाणौघैः अर्ध्यमानः समन्ततः असृग्विमुञ्चन् गात्रेभ्यः शिखिनापाक्रमद्रणात् कुम्भाण्डः कूपकर्णश्च पेततुः मुसलार्दितौ दुद्रुवुः तदनीकानि हतनाथानि सर्वतः विशीर्यमानं स्वबलं दृष्ट्वा बाणोऽस्त्यमर्शनः कृष्णमभ्यद्रवत्सङ्ख्ये रतिः त्वैव सात्यकिं धनुंष्याकृष्य युगपत् बाणः पञ्चशतानि वै एकैकस्मिन् क्षरौ द्वौ सन्दधे रणदुर्मदः तानि चिच्छेद भगवान् धनूंषि युगपद्हरिः सारथिं रथमश्वांश्च हत्वा शङ्कमपूरयत् तन्माता कोटरा नाम नग्ना मुक्तशिरोरुहा पुरोवतस्थे कृष्णस्य पुत्रप्राणरिरक्षया तदस्तिर्यङ्मुखो नग्नाम् अनिरीक्षन् गदाग्रजः बाणश्च तावद्विरथः छिन्नदन्वा विशत्पुरं
विद्राविते भूतगणे ज्वरस्तु त्रिशिराः त्रिपात् अभ्यधावत दाशार्हं दहन्निव दिशो दश अथ नारायणो देवः तं दृष्ट्वा व्यसृतज्वरं माहेश्वरो वैष्णवश्च युयुधाते ज्वरावुभौ माहेश्वरः समाक्रन्दन् वैष्णवेन बलार्दितः अलब्ध्वा भयमन्यत्र भीतो माहेश्वरो ज्वरः शरणार्थी हृषीकेशं तुष्टावः प्रयताञ्जलिः ज्वर उवाच नमामि तु अनन्तशक्तिं परेशं सर्वात्मानं केवलं ज्ञप्तिमात्रं विश्वोत्पत्तिस्थानसंरोधयेतुं यत्तद्ब्रह्म ब्रह्मलिङ्गं प्रशान्तं कालो दैवं कर्म जीवस्वभावः द्रव्यं क्षेत्रं प्राण आत्मा विकारः तत्सङ्गातः बीजरोगः प्रवाहः तन्मायैषा तन्निषेधं प्रपद्ये नानाभावैः लीलयैवोपपन्नैः देवान् साधून् लोकसेतून् बिभर्ष्ये हंस्युन्मार्गान् हिंसया वर्तमानान् जन्मैतत्ते भारहाराय भूमेः तप्तोऽहं ते तेजसा दुस्सहेन शान्तोग्रेणात्युल्बणेन ज्वरेण तावत्तापो देहिनां तेङ्घ्रिमूलं नो सेवेरन्यावदाशानुबद्धाः श्रीभगवानुवाच त्रिशिरस्ते प्रसन्नोऽस्मि ये तु ते मज्वराद्भयं यो नो स्मरति संवादं तस्य तु अन्न भवेद्भयम् इत्युक्तोऽच्युतमानम्य गतो माहेश्वरो ज्वरः बाणस्तु रथमारूढः प्रागाद्योत्स्यञ्जनार्दनं ततो बाहुसहस्रेण नानायुधधरोऽसुरः मुमोच परमक्रुद्धः बाणाञ्चक्रायुधे नृप तस्यास्य तोस्त्राण्यसकृत् चक्रेण क्षुरनेमिना चिच्छेद भगवान् बाहून् शाखा इव वनस्पतेः बाहुषु छिद्यमानेषु बाणस्य भगवान् भवः भक्तानुकम्पी उपव्रज्य चक्रायुधम् अभाषत श्रीरुद्र उवाच त्वं हि ब्रह्म परं ज्योतिः गूढं ब्रह्मणि वाङ्मये यं पश्यन्त्यमलात्मान आकाशमिव केवलं नाभिर्नमोघ्निर्मुखम् अम्बुरेतः द्यौ शीर्षमाशासुतिः अङ्घ्रिरूर्वी चन्द्रो मनो यस्य दृगर्क आत्मा अहं समुद्रो जठरं भुजेन्द्रः रोमाणि यस्य औषधयोऽम्बुवाहाः केशा विरिञ्चो दिशना विसर्गः प्रजापतिर्हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावतारोऽयमकुण्ठधामन् धर्मस्य गुप्त्ये जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेक आद्यः पुरुषोऽद्वितीयः तुर्यस्वदृग्हेतुः अहेतुरीशः प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणः प्रसिद्ध्ये यथैव सूर्यः पिहितश्छायया स्वया छायां च रूपाणि च सञ्चकास्ति एवं गुणेनापि हितो गुणान् त्वम् आत्मप्रदीपः गुणिनश्च भूमन् यन्माया मोहितधियः
पुत्रदारगृहादिषु उन्मज्जन्ति निमज्जन्ति प्रसक्ता वृजिनार्णवे देवदत्तमिमं लब्ध्वा त्रिलोकम् अजितेन्द्रियः यो नाद्रियेत त्वत्पादौ स शोच्यो ह्यात्मवञ्चकः यस्त्वां विसृजते मर्त्य आत्मानं प्रियमीश्वरं विपर्ययेन्द्रियार्थार्थं विषमत्यमृतं त्यजन् अहं ब्रह्माथ विबुधा मुनयश्च अमलाशयाः सर्वात्मना प्रपन्नास्त्वाम् आत्मानं पृष्ठम् ईश्वरं तं त्वा जगस्थित्युदयान्तहेतुम् समं प्रशान्तं सुहृदात्मदैवम् अनन्यमेकं जगदात्मकेतं भवापवर्गाय भजामदेवम् अयं ममेष्टो दयितः अनुवर्ती मया भयं दत्तम् अमुष्य देव सम्पाद्यतां तद्भवतः प्रसादः यथा हि ते दैत्यपतौ प्रसादः श्रीभगवानुवाच यदा त भगवन् त्वं नः करवामः प्रियं तव भवतो यद्व्यवसितं तन्मे साध्वनुमोदितम् अवध्योऽयममाप्येष वैरोचनिसुतोऽसुरः प्रह्लादाय वरो दत्तः न वध्यो मे तवान्वयः दर्पोपशमनायास्य प्रवृक्णा बाहवो मया सूदितं च बलं भूरि यच्च भारायितं भुवः चत्वारोऽस्य भुजाशिष्टा भविष्यन्ति अजरामराः पार्षदमुख्यो भवतः न कुतश्चिद्भयोऽसुरः इति लब्ध्वा भयं कृष्णं प्रणम्य शिरसा सुरः प्राद्युम्निं रथमारोप्य सवध्वा समुपानयत् अक्षौहिण्या परिवृतं सुवासः समलङ्कृतं सपत्नीकं पुरस्कृत्य ययौ रुद्रानुमोदितः स्वराजधानीं समलङ्कृतां ध्वजैः सतोरणैरुक्षितमार्गचत्वरां विवेश शङ्कानकदुन्दुभिस्वनैः अभ्युद्यतः पौरसुहृद्विजातिभिः य एवं कृष्णविजयं शङ्करेण च संयुगं संस्मरेत् प्रातरुत्थाय न तस्य स्यात् पराजयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अनिरुद्धानयनं नाम 63तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।